जय श्री हनुमान मित्रों, आपका मेरे मंत्र धुन चैनल में बहुत बहुत स्वागत है। मित्रों, आज हम कार्य सिद्धि हनुमान मंत्र का 108 जाप करेंगे। मित्रों, इस मंत्र के जाप से आप अपने पसंदीदा कार्य में सफलता हासिल कर सकते हैं। अगर आपका कोई काम बन नहीं रहा, काम अटका हुआ है, आपको कोई रास्ता दिखाई नहीं दे रहा, तो यह मंत्र आपके अटके हुए तथा बिगड़े हुए कामों को पूरा करेगा। नित्य इस हनुमान कार्य सिद्धि मंत्र का जाप कीजिए। यह मंत्र आपको जीवन में आसानी से आगे बढ़ने में मदद करेगा। जीवन में धन दौलत और सफलता को आकर्षित करने के लिए इस मंत्र का जाप किया जाता है। तो आइए मित्रों, हम सभी मिलकर इस दिव्य हनुमान कार्य सिद्धि मंत्र का 108 जाप शुरू करते हैं। तमस्मिन् कार्य निर्योगे प्रमाणं हरिसतं हनुमान यत्नमस्ताय दुःखक्षय करो भव। तमस्मिन् कार्य निर्योगे प्रमाणं हरिसतं हनुमान यत्नमस्ताय दुःखक्षय करो भव। तमस्मिन् कार्य निर्योगे प्रमाणं हरिसतं हनुमान यत्नमस्ताय दुःखक्षय करो भव। तमस्मिन् कार्य निर्योगे प्रमाणं हरिसतं हनुमान यत्नमस्ताय दुःखक्षय करो भव। तमस्मिन् कार्य निर्योगे प्रमाणं हरिसतं हनुमान यत्नमस्ताय दुःखक्षय करो भव। तमस्मिन् कार्य निर्योगे प्रमाणं हरिसतं हनुमान यत्नमस्ताय दुःखक्षय करो भव। तमस्मिन् कार्य निर्योगे प्रमाणं हरिसतं हनुमान यत्नमस्ताय दुःखक्षय करो भव। तमस्मिन् कार्य निर्योगे प्रमाणं हरिसतं हनुमान यत्नमस्ताय दुःखक्षय करो भव। तमस्मिन् कार्य निर्योगे प्रमाणं हरिसतं हनुमान यत्नमस्ताय दुःखक्षय करो भव। तमस्मिन् कार्य निर्योगे प्रमाणं हरिसतं हनुमान यत्नमस्ताय दुःखक्षय करो भव। तमस्मिन् कार्य निर्योगे प्रमाणं हरिसतं हनुमान यत्नमस्ताय दुःखक्षय करो भव। तमस्मिन् कार्य निर्योगे प्रमाणं हरिसतं हनुमान यत्नमस्ताय दुःखक्षय करो भव। तमस्मिन् कार्य निर्योगे प्रमाणं हरिसतं हनुमान यत्नमस्ताय दुःखक्षय करो भव। तमस्मिन् कार्य निर्योगे प्रमाणं हरिसतं हनुमान यत्नमस्ताय दुःखक्षय करो भव। तमस्मिन् कार्य निर्योगे प्रमाणं हरिसतं हनुमान यत्नमस्ताय दुःखक्षय करो भव। तमस्मिन् कार्य निर्योगे प्रमाणं हरिसतं हनुमान यत्नमस्ताय दुःखक्षय करो भव।
तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान् यत्नमस्ताय दुःखक्षये करो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान् यत्नमस्ताय दुःखक्षये करो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान् यत्नमस्ताय दुःखक्षये करो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान् यत्नमस्ताय दुःखक्षये करो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान् यत्नमस्ताय दुःखक्षये करो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान् यत्नमस्ताय दुःखक्षये करो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान् यत्नमस्ताय दुःखक्षये करो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान् यत्नमस्ताय दुःखक्षये करो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान् यत्नमस्ताय दुःखक्षये करो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान् यत्नमस्ताय दुःखक्षये करो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान् यत्नमस्ताय दुःखक्षये करो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान् यत्नमस्ताय दुःखक्षये करो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान् यत्नमस्ताय दुःखक्षये करो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान् यत्नमस्ताय दुःखक्षये करो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान् यत्नमस्ताय दुःखक्षये करो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान् यत्नमस्ताय दुःखक्षये करो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान् यत्नमस्ताय दुःखक्षये करो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान् यत्नमस्ताय दुःखक्षये करो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान् यत्नमस्ताय दुःखक्षये करो भव। तमस्मिन् कार्ये निर्योगे
प्रमाणं हरिसतं हनुमान यत्नमस्ताय दुःखक्षये करो भव तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान यत्नमस्ताय दुःखक्षये करो भव तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान यत्नमस्ताय दुःखक्षये करो भव तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान यत्नमस्ताय दुःखक्षये करो भव तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान यत्नमस्ताय दुःखक्षये करो भव तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान यत्नमस्ताय दुःखक्षये करो भव तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान यत्नमस्ताय दुःखक्षये करो भव तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान यत्नमस्ताय दुःखक्षये करो भव तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान यत्नमस्ताय दुःखक्षये करो भव तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान यत्नमस्ताय दुःखक्षये करो भव तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान यत्नमस्ताय दुःखक्षये करो भव तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान यत्नमस्ताय दुःखक्षये करो भव तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान यत्नमस्ताय दुःखक्षये करो भव तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान यत्नमस्ताय दुःखक्षये करो भव तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान यत्नमस्ताय दुःखक्षये करो भव तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान यत्नमस्ताय दुःखक्षये करो भव तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान यत्नमस्ताय दुःखक्षये करो भव तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान यत्नमस्ताय दुःखक्षये करो भव तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं हनुमान यत्नमस्ताय दुःखक्षये करो भव तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं
हनुमान यत्नमस्ताय दुःखक्षय करो भव। तमस्मिन् कार्यनिर्योगे प्रमाणं हरिसतम्। हनुमान यत्नमस्ताय दुःखक्षय करो भव। तमस्मिन् कार्यनिर्योगे प्रमाणं हरिसतम्। हनुमान यत्नमस्ताय दुःखक्षय करो भव। तमस्मिन् कार्यनिर्योगे प्रमाणं हरिसतम्। हनुमान यत्नमस्ताय दुःखक्षय करो भव। तमस्मिन् कार्यनिर्योगे प्रमाणं हरिसतम्। हनुमान यत्नमस्ताय दुःखक्षय करो भव। तमस्मिन् कार्यनिर्योगे प्रमाणं हरिसतम्। हनुमान यत्नमस्ताय दुःखक्षय करो भव। तमस्मिन् कार्यनिर्योगे प्रमाणं हरिसतम्। हनुमान यत्नमस्ताय दुःखक्षय करो भव। तमस्मिन् कार्यनिर्योगे प्रमाणं हरिसतम्। हनुमान यत्नमस्ताय दुःखक्षय करो भव। तमस्मिन् कार्यनिर्योगे प्रमाणं हरिसतम्। हनुमान यत्नमस्ताय दुःखक्षय करो भव। तमस्मिन् कार्यनिर्योगे प्रमाणं हरिसतम्। हनुमान यत्नमस्ताय दुःखक्षय करो भव। तमस्मिन् कार्यनिर्योगे प्रमाणं हरिसतम्। हनुमान यत्नमस्ताय दुःखक्षय करो भव। तमस्मिन् कार्यनिर्योगे प्रमाणं हरिसतम्। हनुमान यत्नमस्ताय दुःखक्षय करो भव। तमस्मिन् कार्यनिर्योगे प्रमाणं हरिसतम्। हनुमान यत्नमस्ताय दुःखक्षय करो भव। तमस्मिन् कार्यनिर्योगे प्रमाणं हरिसतम्। हनुमान यत्नमस्ताय दुःखक्षय करो भव। तमस्मिन् कार्यनिर्योगे प्रमाणं हरिसतम्। हनुमान यत्नमस्ताय दुःखक्षय करो भव। तमस्मिन् कार्यनिर्योगे प्रमाणं हरिसतम्। हनुमान यत्नमस्ताय दुःखक्षय करो भव। तमस्मिन् कार्यनिर्योगे प्रमाणं हरिसतम्। हनुमान यत्नमस्ताय दुःखक्षय करो भव। तमस्मिन् कार्यनिर्योगे प्रमाणं हरिसतम्। हनुमान यत्नमस्ताय दुःखक्षय करो भव। तमस्मिन् कार्यनिर्योगे प्रमाणं हरिसतम्। हनुमान यत्नमस्ताय दुःखक्षय करो भव। तमस्मिन् कार्यनिर्योगे प्रमाणं हरिसतम्। हनुमान यत्नमस्ताय
दुःखक्षयकरो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं। हनुमान् यत्नमस्ताय दुःखक्षयकरो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं। हनुमान् यत्नमस्ताय दुःखक्षयकरो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं। हनुमान् यत्नमस्ताय दुःखक्षयकरो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं। हनुमान् यत्नमस्ताय दुःखक्षयकरो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं। हनुमान् यत्नमस्ताय दुःखक्षयकरो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं। हनुमान् यत्नमस्ताय दुःखक्षयकरो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं। हनुमान् यत्नमस्ताय दुःखक्षयकरो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं। हनुमान् यत्नमस्ताय दुःखक्षयकरो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं। हनुमान् यत्नमस्ताय दुःखक्षयकरो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं। हनुमान् यत्नमस्ताय दुःखक्षयकरो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं। हनुमान् यत्नमस्ताय दुःखक्षयकरो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं। हनुमान् यत्नमस्ताय दुःखक्षयकरो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं। हनुमान् यत्नमस्ताय दुःखक्षयकरो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं। हनुमान् यत्नमस्ताय दुःखक्षयकरो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं। हनुमान् यत्नमस्ताय दुःखक्षयकरो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं। हनुमान् यत्नमस्ताय दुःखक्षयकरो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं। हनुमान् यत्नमस्ताय दुःखक्षयकरो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं। हनुमान् यत्नमस्ताय दुःखक्षयकरो भव। तमस्मिन् कार्ये निर्योगे प्रमाणं हरिसतं। हनुमान् यत्नमस्ताय दुःखक्षयकरो भव।
तमस्मिन् कार्यनिर्योगे प्रमाणं हरिसतं हनुमान् यत्नमस्ताय दुःखक्षये करो भव। तमस्मिन् कार्यनिर्योगे प्रमाणं हरिसतं हनुमान् यत्नमस्ताय दुःखक्षये करो भव। तमस्मिन् कार्यनिर्योगे प्रमाणं हरिसतं हनुमान् यत्नमस्ताय दुःखक्षये करो भव। तमस्मिन् कार्यनिर्योगे प्रमाणं हरिसतं हनुमान् यत्नमस्ताय दुःखक्षये करो भव। तमस्मिन् कार्यनिर्योगे प्रमाणं हरिसतं हनुमान् यत्नमस्ताय दुःखक्षये करो भव। तमस्मिन् कार्यनिर्योगे प्रमाणं हरिसतं हनुमान् यत्नमस्ताय दुःखक्षये करो भव। तमस्मिन् कार्यनिर्योगे प्रमाणं हरिसतं हनुमान् यत्नमस्ताय दुःखक्षये करो भव। तमस्मिन् कार्यनिर्योगे प्रमाणं हरिसतं हनुमान् यत्नमस्ताय दुःखक्षये करो भव। तमस्मिन् कार्यनिर्योगे प्रमाणं हरिसतं हनुमान् यत्नमस्ताय दुःखक्षये करो भव। तमस्मिन् कार्यनिर्योगे प्रमाणं हरिसतं हनुमान् यत्नमस्ताय दुःखक्षये करो भव। तमस्मिन् कार्यनिर्योगे प्रमाणं हरिसतं हनुमान् यत्नमस्ताय दुःखक्षये करो भव। तमस्मिन् कार्यनिर्योगे प्रमाणं हरिसतं हनुमान् यत्नमस्ताय दुःखक्षये करो भव।